श्रीरामपट्टाभिषेकः शिरस्यञ्जलिमाधाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठम् रामम् सत्यपराक्रमम् पूजिता मामिका माता दत्तम् राज्यमिदम् मम तद्ददामि पुनस्तुभ्यम् यथा त्वम् अददा मम धुरमुकाकिनान्यस्ताम् वृषभेण बलीयसा किशोरीव गुरुम् भारम् न वोढुमहमुत्सहे वारिवेगेन महता भिन्नः सेतुरिवक्षरन् दुर्बन्धनमिदम् मन्ये राज्यच्छिद्रमसंवृतम् गतिम् खरैवाश्वस्य हंसस्येव च वायसः नान्वेतुमुत्सहे राम तव मार्गमरिन्दम यथा चारोपितो वृक्षो जातश्चान्तरनिवेशने महांश सुदुरारोहो महास्कन्धप्रशाखवान् शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थम् यस्य हेतोः स रोप्यते येषोपमा महाबाहो त्वदर्थम् वेत्तुमर्हसि यद्यस्मान्मनुजेन्द्रत्वम् भक्तान् भृत्यान्न शाधिः जगदद्याभिषिक्तम् त्वाम् अनुपश्यतु सर्वतः प्रतपन्तम् इवादित्यम् मध्याह्ने दीप्ततेजसम् तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव यावदा वर्तते चक्रम् यावती च वसुन्धरा तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तय भरतस्य वचः श्रुत्वा रामः परपुरञ्जयः तथेति प्रतिजग्राह निशसादासने शुभे ततः शत्रुघ्नवचनान् निपुणाश्मश्रुवर्धकाः सुखहस्ताशुशीघ्राश्च राघवम् पर्युपासता पूर्वम् तु भरते स्नाते लक्ष्मणे च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे विशोधितजटस्नातः चित्रमाल्यानुलेपनः महार्हवसनो रामः तस्थौ तत्र श्रियाज्वलन् प्रतिकर्म च रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्धनः प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः आत्मनैव तदा चक्रुः मनस्विन्यो मनोहरम् ततो वानरपत्नीनाम् सर्वासामेव शोभनम् चकारयत्नात् कौसल्या प्रहृष्टा पुत्रलालसा ततः शत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः योजयत्वाभिचक्राम रथम् सर्वाङ्गशोभनम् अर्कमण्डलसङ्काशम् दिव्यम् दृष्ट्वा रथोत्तमम् आरुरोह महाबाहु रामः सत्यपराक्रमः सुग्रीवो हनुमांश्चैव महेन्द्रसदृशद्युति स्नातो दिव्यनिभैर्वस्त्रैः जग्मतु शुभकुण्डलौ पराभरणसम्पन्ना ययुस्ताः शुभकुण्डलाः सुग्रीवपत्न्यः सीता च द्रष्टुम् नगरमुत्सुकाः अयोध्यायाम् तु सचिवा राज्ञो दशरथस्य ये पुरोहितम् पुरस्कृत्य मन्त्रयामासुरर्थवत् अशोको विजयश्चैव सुमन्त्रश्चैव संगताः मन्त्रयन् रामवृद्ध्यर्थम् नगरस्य च सर्वमेवाभिषेकार्थम् जयार्हस्य महात्मनः कर्तुमर्हसि रामस्य यद्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दिश्यतु पुरोहितम् नगरान्निर्ययुर्तूर्णम् रामदर्शनबुद्धयः हरियुक्तम् सहस्राक्षो रथमिन्द्रैवानघः प्रययौ रथमास्थाय
रामो नगरमुत्तमम् जग्राह भरतो रश्मीन् शत्रुघ्नश्छत्रमाददे लक्ष्मणो व्यजनम् तस्य मूर्ध्नि सम्पर्यवीजयत् श्वेतम् च बालव्यजनम् जग्राह पुरतस्थितः अपरम् चन्द्रसंकाशम् राक्षसेन्द्रो विभीषणः ऋषिसङ्घैस्तदाकाशे देवैश्च समरुद्गणैः तूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः ततः शत्रुञ्जयम् नाम कुञ्जरम् पर्वतोपमम् आरुरोह महातेजाः सुग्रीवप्लवगर्षभः नवनागसहस्राणि ययुरास्थाय वानराः मानुषम् विग्रहम् कृत्वा सर्वाभरणभूषिताः शङ्खशब्दप्रणादैश्च दुन्दुभीनाम् च निस्वनैः प्रययौ पुरुषव्याघ्रः ताम् पुरीम् हर्म्यमालिनीम् ददृशुस्ते समायान्तम् राघवम् सपुरःसरम् विराजमानम् वपुषा रथेनातिरथम् तदा ते वर्धयित्वा काकुत्स्थम् रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानम् भ्रातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिभिर्वृतः श्रिया विरुरुचे रामो नक्षत्रैरिव चन्द्रमाः स पुरोगामिभिस्तूर्यैः तालस्वस्तिकपाणिभिः प्रव्याहरद्भिर्मुदितैः मङ्गलानि ययो वृतः अक्षतम् जातरूपम् च गावः कन्यास्तथा द्विजाः नरामोदकहस्ताश्च रामस्य पुरतो ययुः सख्यम् च रामः सुग्रीवे प्रभावम् चानिलात्मजे वानराणाम् च तत्कर्म राक्षसानाम् च तद्बलम् विभीषणस्य संयोगम् आचचक्षे च मन्त्रिणाम् श्रुत्वा तु विस्मयम् जग्मुः अयोध्यापुरवासिनः द्युतिमाने तदाख्याय रामो वानरसंवृतः हृष्टपुष्टजनाकीर्णाम् अयोध्याम् प्रविवेशः ततो ह्यभ्युच्छ्रयन् पौराः पताकास्ते गृहे गृहे ऐक्ष्वाकाध्युषितम् रम्यम् आससादपितुर्गृहम् अथाब्रवीद् राजपुत्रो भरतम् धर्मिणाम् वरम् अर्थोपहितया वाचा मधुरम् रघुनन्दनः पितुर्भवनम् आसाद्य प्रविश्य च महात्मनः कौसल्याम् च सुमित्राम् च कैकेयीमभिवादय यच्च मद्भवनम् श्रेष्ठम् शाशोकवनिकम् महत् मुक्तावैदूर्यसङ्कीर्णम् सुग्रीवाय निवेदय तस्य तद्वचनम् श्रुत्वा भरतः सत्यविक्रमः पाणौ गृहीत्वा सुग्रीवम् प्रविवेशतमालयम् ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विविशु क्षिप्रम् शत्रुघ्नेन प्रचोदिताः उवाच च महातेजाः सुग्रीवम् राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो सौवर्णान् वानरेन्द्राणाम् चतुर्णाम् चतुरो घटान् ददौ क्षिप्रम् स सुग्रीवः सर्वरत्नविभूषितान् यथा प्रत्यूषसमये चतुर्णाम् सागराम्भसाम् पूर्णैर्घटैः प्रतीक्षध्वम् तथा कुरुत वानराः एवमुक्ता महात्मानो वानराः वारणोपमाः उत्पेतुर्गगनम् शीघ्रम् गरुडानिलशीघ्रगाः जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः ऋषभश्चैव कलशान् जलपूर्णानथानयन् नदीशतानाम् पञ्चानाम् जलम् कुम्भेषु चाहरन् पूर्वात् समुद्रात् कलशम् जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितम् ऋषभो दक्षिणात् पूर्णम् समुद्राज्जलमाहरत् रक्तचन्दनशाखाभिः संवृतम् काञ्चनम् घटम् गवयः पश्चिमात् तोयम् आजहारमहार्णवात् रत्नकुम्भेन महता शीतम् मारुतविक्रमः
उत्तराच्च जलम् शीघ्रम् गरुडानिलविक्रमः आजहार स धर्मात्मा नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैः आनीतम् प्रेक्ष्य तज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च न्यवेदयत् ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामम् रत्नमये पीठे सह सीतम् न्यवेशयत् वसिष्ठो वामदेवश्च जाबालिरथकाश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अभ्यषिञ्चन्नरव्याघ्रम् प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षम् वसवो वासवम् यथा ऋत्विग्भिर्ब्राह्मणैः पूर्वम् कन्याभिर्मन्त्रिभिस्तथा योधैश्चैवाभ्यषिञ्चस्ते सम्प्रहृष्टाः सनेगमैः सर्वौषधिरसैर्दिव्यैः दैवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ब्रह्मणा निर्मितम् पूर्वम् किरीटम् रत्नशोभितम् अभिषिक्तः पुरा येन मनुस्तम् दीप्ततेजसम् तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायाम् हेमक्लुप्तायाम् शोभितायाम् महाजनैः रत्नैर्नानाविधैश्चैव चित्रितायाम् सुशोभनैः नानारत्नमये पीठे कल्पयित्वा यथाविधि किरीटेन ततः पश्चात् वसिष्ठेन महात्मना ऋत्विग्भिर्भूषणैश्चैव समयोक्ष्यत राघवः छत्रम् तु तस्य जग्राह शत्रुघ्नः पाण्डरम् शुभम् श्वेतम् च बालव्यजनम् सुग्रीवो वानरेश्वरः अपरम् चन्द्रसङ्काशम् राक्षसेन्द्रो विभीषणः मालाम् ज्वलन्तीम् वपुषा काञ्चनीम् शतपुष्कराम् राघवाय ददौ वायुः वासवेन प्रचोदितः सर्वरत्नसमायुक्तम् मणिरत्नविभूषितम् मुक्ताहारम् नरेन्द्राय ददौ शक्रप्रचोदितः प्रजगुर्देवगन्धर्वा नन्दुश्चाप्सरो गणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवु राघवोत्सवे सहस्रशतमश्वानाम् धेनूनाम् च गवाम् तथा ददौ शतम् वृषान् पूर्वम् द्विजेभ्यो मनुजर्षभः 30 कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अर्करश्मिप्रतीकाशम् काञ्चनीम् मणिविग्रहाम् सुग्रीवाय स्रजम् दिव्याम् प्रायच्छन्मनुजर्षभः वैदूर्यमणिचित्रे च चन्द्ररश्मिविभूषिते वालिपुत्राय धृतिमान् अङ्गदायाङ्गदे ददौ मणिप्रवरजुष्टम् च मुक्ताहारमनुत्तमम् सीतायै प्रददौ रामः चन्द्ररश्मिसमप्रभम् अरजे वाससी दिव्ये शुभान्याभरणानि च अवेक्षमाणा वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठाद्धारम् जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारम् च मुहुर्मुहुः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजाम् प्रदेहि सुभगे हारम् यस्य तुष्टासि भामिनी तेजो धृतिर्यशो दाक्ष्यम् सामर्थ्यम् विनयो नयः पौरुषम् विक्रमो बुद्धिः यस्मिन्नेतानि नित्यदा ददौ सा वायुपुत्राय तम् हारमसिते क्षणा हनुमांस्तेन हारेण शुशुभे वानरर्षभः चन्द्रांशुचयगौरेण श्वेताभ्रेण यथाचलः ततो विविधमैन्दाभ्याम् नीलाय च परन्तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्वे वानरवृद्धाश्च ये चान्ये वानरेश्वराः
वासोभिर्भूषणैश्चैवम् यथार्हम् प्रतिपूजिताः विभीषणोऽथ सुग्रीवो हनुमाञ्जाम्बवांस्तथा सर्वे वानरमुख्याश्च रामेणाक्लिष्टकर्मणा यथार्हम् पूजिताः सर्वे कामैरत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यथा गतम् नत्वा सर्वे महात्मानम् ततस्ते प्लवगर्षभाः विसृष्टाः पार्थिवेन्द्रेण किष्किन्धाम् अभ्युपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनम् पूजितश्चैव रामेण किष्किन्धाम् प्राविशत्पुरीम् विभीषणोऽपि धर्मात्मा सहतैर्नैऋतर्षभैः लब्ध्वा कुलधनम् राजा लङ्काम् प्रायात् विभीषणः स राज्यमखिलम् शासन् निहतारिर्महायशाः राघवः परमोदारो रराजपरया मुदा उवाच लक्ष्मणम् रामो धर्मज्ञम् धर्मवत्सलः आतिष्ठ धर्मज्ञ मया सहेमाम् गाम् पूर्वराजाध्युषिताम् बलेन तुल्यम् मया त्वम् पितृभिर्धृताया ताम् यौवराज्ये धुरमुद्वहस्व सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रिरुपैति योगम् नियुज्यमानोऽपि च यौवराज्ये ततोऽभ्यषिञ्चत् भरतम् महात्मा पौण्डरीकाश्वमेधाभ्याम् वाजपेयेन चासकृत् अन्यैश्च विविधैर्यज्ञैः अयजत् पार्थिवात्मजः राज्यम् 10 सहस्राणि प्राप्य वर्षाणि राघवः शताश्वमेधानाजह्रे सदश्वान् भूरि दक्षिणान् आजानुलम्बबाहुः स महास्कन्दप्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयत् राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईजे बहुविधैर्यज्ञैः ससुहृज्ञातिबान्धवैः न पर्यदेवन् विधवा न च व्यालकृतम् भयम् न व्याधिजम् भयम् वापि रामे राज्यम् प्रशासति निर्दस्युरभवल्लोको नानर्थः कञ्चिदस्पृशत् न च स्म वृद्धा बालानाम् प्रेतकार्याणि कुर्वते सर्वम् मुदितमेवासीत् सर्वो धर्मपरोऽभवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यम् प्रशासति रामो रामो राम इति प्रजानामभवन् कथाः रामभूतम् जगदभूत् रामे राज्यम् प्रशासति नित्यपुष्पा नित्यफलाः तरवस्कन्धविस्तृताः काले वर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः ब्राह्मणा क्षत्रिया वैश्याः शूद्रालोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः आसन् प्रजा धर्मरता रामे शासति नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः 10 वर्षसहस्राणि 10 वर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् धन्यम् यशस्यमायुष्यम् राज्ञाम् च विजयावहम् आदिकाव्यमिदम् त्वार्षम् पुरा वाल्मीकिना कृतम् यः पठेत् शृणुयान् लोके नरः पापाद्विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनम् महीम् विजयते राजा रिपुंश्चाप्यधितिष्ठति राघवेण यथा माता सुमित्रा लक्ष्मणेन च भरतेन च कैकेयी जीवपुत्रास्तथा स्त्रियः
भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः श्रुत्वा रामायणमिदम् दीर्घमायुश्च विन्दति रामस्य विजयम् चैव सर्वमक्लिष्टकर्मणः शृणोति य इदम् काव्यम् आर्षम् वाल्मीकिना कृतम् श्रद्दधानोजितक्रोधो दुर्गाण्यतितरत्यसौ समागमम् प्रवासान्ते लभते चापि बान्धवैः प्रार्थिताम् च वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वताम् विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेत महीम् राजा प्रवासी स्वस्तिमान् व्रजेत् स्त्रियो रजस्वला श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयंश्च पटंश्चेमम् इतिहासम् पुरातनम् सर्वपापैः प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यम् श्रोतव्यम् क्षत्रियैर्द्विजात् ऐश्वर्यम् पुत्रलाभश्च भविष्यति न संशयः रामायणमिदम् कृत्स्नम् शृण्वतः पठतः सदा प्रीयते सततम् रामः स हि विष्णुः सनातनः आदिदेवो महाबाहुः हरिर्नारायणप्रभुः साक्षाद्रामो रघुश्रेष्ठो शेषो लक्ष्मण उच्यते कुटुम्बवृद्धिम् धनधान्यवृद्धिम् स्त्रियश्च मुख्याः सुखमुत्तमम् च श्रुत्वा शुभम् काव्यमिदम् महार्थम् प्राप्नोति सर्वाम् भुवि चार्थसिद्धिम् आयुष्यमारोग्यकरम् यशस्यम् सौभ्रातृकम् बुद्धिकरम् शुभम् च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करम् ऋद्धिकामैः एवमेतत्पुरावृत्तम् आख्यानम् भद्रमस्तु वः प्रव्याहरत विस्रब्धम् बलम् विष्णो प्रवर्धताम् देवाश्च सर्वे तुष्यन्ति ग्रहणाच्छ्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये क्षेमाम् संहिताम् ऋषिणा कृताम् लेखयन्तीह च नराः तेषाम् वासस्त्रिविष्टपे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24सहस्रिकायाम् संहितायाम् युद्धकाण्डे श्रीरामपट्टाभिषेको नाम 31 उत्तरशततमः सर्गः। श्रीराम जयम्।